दशकं भगवन्महिमानुवर्णनम् सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्या निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरु ब्रह्मतत्त्वं ब्रह्मतत्वं, साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम् एवं दुर्लभ्यवस्तून्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचा धिया वा भवति बत जनक्षुद्रतैव स्फुटेयम् एते तावद्वयं तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः सत्वं यत्तत्पराभ्याम् अपरिकलनतो निर्मलं तेन तावद्भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशश्रूयते व्यासवाक्यं तत् स्वच्छत्वाद्यदच्छादितपरसुखचिद्गर्भनिर्भासरूपम् तस्मिन् धन्यारमन्दे श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्बे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्तावलिसुभगतमे निर्मलब्रह्मसिन्धौ कल्लोलोलासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कळस्त्वं सकल इति वच त्वत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियामि क्षणाख्यां लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्यासं शुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा दधासि स्वमहिमविभवाकुण्ठ वैकुण्ठरूपम् तत्ते प्रत्यग्रधाराधरलितकलायावलिकेलिकारं लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारं लक्ष्मीनिषङ्गलीलानिलय सिञ्जत्सञ्जिन्दकानां वपुरनुकलये मारुतागारनाथा कष्टा ते सृष्टिचेष्टा बहुतरभव खेदावहा जीवभाजाम् इत्येवं पूर्वमालोचितमजित मया नैव मद्याभिजाने नो चेज्जीवाः कथं वा मधुरतरमिदं त्वत्त्वपुश्चिद्रसार्द्रं नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधाम्भोधिपूरेरमेरन् नम्राणां सन्निधस्ते सततमपि पुरस्तैरनभ्यर्थितानपि अर्थान् कामानजस्रं वितरसि परमानन्दसान्द्रां गतिं च इत्थं निःशेषलभ्यो निरवधिकफल पारिजातो हरे त्वं क्षुद्रं तं शक्रवाणी द्रुममभिलषति व्यर्थमर्थिव्रजोऽयम् कारुण्यात् काममन्यं ददति खलु परे स्वात्मदस्त्वं विशेषात् ऐश्वर्यादिशतेऽन्ये जगति परजने स्वात्मनोऽपिश्वरस्त्वं त्वय्युच्छैरारमन्दि प्रतिपदमधुरे चेतनास्पीतभाग्याः त्वं चात्मा राम एवेति नमस्ते ऐश्वर्यं शङ्करादीश्वरविनियमनं विश्वतेजोहराणां तेजस्संहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अङ्गा संगा सदा श्रीरखिलविदसि न क्वापि ते सङ्गवार्ता मुरहर भगवत् शब्दमुख्याश्रयोऽसि